श्रीमत्पयोनिधिनिकेतन चक्रपाणे भोगीन्द्र भोगमणिरञ्जित पुण्यमूर्ते योगीश शाश्वत शरण्य भवाब्धिपोता लक्ष्मी नृसिंह मम देहि करावलम्बम्। ब्रह्मेन्द्र रुद्र मरुदर्क किरीट कोटि सङ्घट्टिताङ्घ्रि कमलामल कान्तिकान्त लक्ष्मीलसत्कुच सरोरुह राजहंस लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसार सागर विशाल कराल काल नक्रग्रहग्रसन निग्रह विग्रहस्य मग्नस्य रागलसदूर्मिनि पीडितस्य लक्ष्मी नृसिंह मम देहि कर।